नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः कर्मसन्न्यासयोगमिति पञ्चम अध्यायात् समुद्धृतः 20तमः श्लोकः अहमत्र पठामि। न प्रहृष्येत् प्रियं प्राप्य नोद्विजेत् प्राप्य च प्रियं स्थिरबुद्धिरसम्मूढो ब्रह्मविद् ब्रह्मणि स्थितः। अतः श्लोकस्य पदच्छेदः न प्रहृष्येत् प्रियं प्राप्य न उद्विजेत् प्राप्य च अप्रियं स्थिरबुद्धिः असम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः। अनन्तरमन्वयः स्थिरबुद्धिः असम्मूढः ब्रह्मणि स्थितः ब्रह्मविद् प्रियं प्राप्य न प्रहृष्येत् अप्रियं प्राप्य न उद्विजेत् च। अन्ते श्लोकस्य सारांशश्च स्थिरप्रज्ञः मोहरहितश्च ब्रह्मज्ञानी स्वस्व अभीष्टे लभ्यमाने सदि सन्तुष्टचित्तः अलभ्यमाने सदि व्याकुलचित्तश्च न भवति। सः निर्द्वन्द्वः समचित्तश्च सदा वर्तते इति श्लोकस्य सारांशः। धन्यवादः।